तस्मिन् यदा देवी कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति। मात्राये स्पर्शास्तु कौन्तेयी शीतोष्ण सुखदुःखदा गणापायनो नित्य तांसि तिक्षस्व भारत। नैनं चन्दन्ति शस्त्राणि नैनं दहति पावक न चैनं क्लेनयन्तापो न शोषयति मारुतः। नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपस्य धर्मस्य त्रायते महतो भयात्। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गोषु कर्मणि। यज्ञशिष्टासिनः सन्तो मचन्ते सर्वकिल्बिषैः भुजन्ते ते त्वगं पापाये पचन्ति आत्मकारणात्। एवं परम्परा प्रान्तम् एवं राजर्षयो विदुः सकाले नेह महत योग नष्ट परन्तप। यदा यदा हि धर्मस्य ग्लानिर्भवति भारतः अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्।